मीनाक्षरसमाम्नाय मध्यमहेश्वरात् कृष्णं व्याकरणं प्रोक्तं रश्मिकान्मये नमः। वाक्यकारं वदोचिं भाष्यकारं वदन्ति पाणिनिं सूत्रकारं च प्रणतोऽस्मि निश्चयम्। ॐ नमः पाणिनिकाभ्यां वदन्ति शब्दे तिलोकं नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यो। ह्यः कः विचारः आरब्धः अत्र? यदि एकस्य क्रियाद्वये एकं कर्म भवति, एकस्मात् धातोः विधीयमानेन प्रत्ययेन किञ्चित् कर्म उच्यते, अन्यस्मात् धातोः विधीयमानेन प्रत्ययेन कर्म नोच्यते, तर्हि कर्मसंज्ञकात् तस्मात् केन आदेशेन विभक्तिं कुर्मः इति संशयः आरब्धः। तस्य समाधानत्वेन इयं कारिका कृता। यथा पुस्तकं क्रीत्वा पठति इति कर्तरिप्रयोगः, तत्र तु संशयः नास्ति। पुस्तकं क्रीत्वा पठ्यते इति पश्यामश्चेत् पठनिरूपितकर्मत्वं पुस्तके, क्रयणनिरूपितकर्मत्वं पुस्तके अस्ति। कर्तरिप्रयोगे वा भवतु कर्मणि प्रयोगे वा भवतु उभयत्रापि कर्मत्वं पुस्तकस्य अस्ति एव। परन्तु पठ्यते इति कर्मणि प्रत्ययविधानात् तेन कर्मणः अभिधानात् पुस्तक इति कर्मसंज्ञकात् उक्ते कर्मणि प्रथमा भवति। क्री धातोः क्त्वा प्रत्ययः, क्त्वा इति कृत्प्रत्ययः अस्ति, एषः भावार्थे विहितः। किमर्थम् एवं वदन्ति चेत् अव्ययसंज्ञकः यः कोऽपि कृत्प्रत्ययः भवति तस्य प्रत्ययस्य अर्थः भावः एव अर्थः भवति इति कश्चन सिद्धान्तः अस्ति। अव्ययसंज्ञकः कृतः भावे अर्थे भवन्ति। तुमुन् अव्ययसंज्ञकः कृत्प्रत्ययः, त्वा अव्ययसंज्ञकः कृत्प्रत्ययः, नम अव्ययसंज्ञकः कृत्प्रत्ययः। अतः एताः ये सन्ति एतेषां सर्वेषामपि अव्ययसंज्ञा भवति। भोक्तुं भोक्त्वा, भोजं भोजं, कृत्वा, कर्तुं, कारं कारम्, एवं नमुलन्ताः, तुमुनन्ताः, त्वान्ताः, तोसुन्नन्ताः केचन प्रत्ययाः सन्ति कृत्प्रत्ययाः, तदन्तानाम् अव्ययमिति संज्ञा भवति। अतः एते ये अव्ययसंज्ञकाः भवन्ति ते धातुभ्यः भावे अर्थे भवन्ति इति कश्चन सिद्धान्तः वर्तते। एतेन आधारेण कृत्वा इत्यत्र तु कर्म अनुक्तम्, अतः क्रीत्वा इत्यत्र त्वा प्रत्ययेन कर्म तु अनभिहितम् भवतु, सः अन्यस्मिन् कस्मिंश्चित् अपि अर्थे भवतु नाम, परन्तु अत्र कस्मिन् अर्थे क्त्वा नास्ति, कर्मण्यर्थे नास्ति। अतः अत्र विद्यमानः यः क्त्वा प्रत्ययः कः तु कर्मणि न वर्तते इति कृत्वा कर्मसंज्ञकः यः पुस्तक इति वर्तते तस्मात् द्वितीया भवेत्। स्पष्टं खलु? पुस्तकं क्रीत्वा पठति इत्यत्र तु नास्ति क्लेशः। पुस्तकं क्रीत्वा पठ्यते इति प्रयोगे तु पठ्यते इति तिङन्तेन कर्मणः अभिधानं, क्रीत्वा इति कृदन्तेन कर्मणः अभिधानं नास्ति। कृदन्तमाधारीकृत्य अत्र द्वितीया कर्तव्या कर्मसंज्ञका पुस्तकशब्दात्, तथा तिङन्तमाधारीकृत्य कर्मसंज्ञकात् पुस्तक इति शब्दात् प्रथमा कर्तव्या वा इति प्रश्नः। तर्हि समाधानं किम्? प्रधानेतरयोर्यत्र द्रव्यस्य क्रिययोः पृथक् शक्तिर्गुणाश्रया तत्र प्रधानम् अनुरुध्यते। प्रधानेतरयोः यत्र द्रव्यस्य क्रिययोः पृथक् शक्तिः गुणाश्रया तत्र यत्र यस्मिन् प्रयोगे प्रधानेतरयोः, प्रधान इतरयोः, प्रधानम् अप्रधानम्, क्रिययोः, प्रधानेतरयोः क्रिययोः यत्र
द्रव्यस्य पृथक् शक्तिः तत्र गुणाश्रया प्रधानम् अनुरुध्यते इति एतस्य अन्वयः। यत्र प्रधानेतरयोः क्रिययोः द्रव्यस्य पृथक् शक्तिः तत्र गुणाश्रया प्रधानम् अनुरुध्यते इति एतस्य अन्वयः। कथम् अर्थः भवति इति पश्यन्तु। यत्र यस्मिन् प्रयोगे प्रधानेतरयोः प्रधानस्य तदितरस्य प्रधानम् अप्रधानम् प्रधानादितरं नाम अप्रधानम् प्रधानेतरयोः अत्र प्रधानेतरयोः इति द्विवचनमस्ति। अतः प्रधानस्यापि तदितरस्यापि स्वीकारः भवति। प्रधानेतरयोः नाम प्रधानम् अप्रधानम् अनयोः क्रिययोः क्रियाद्वयं वर्तते। एका प्रधानक्रिया अपर अप्रधानक्रिया। तयोः क्रिययोः द्रव्यस्य द्रव्यं यद्वर्तते अत्रैव पश्यन्तु। पुस्तकं क्रीत्वा पठति इत्यत्र पठनक्रिया क्रयणक्रिया। अत्र प्रधानक्रिया वर्तते पठनक्रिया, अप्रधानक्रिया अस्ति क्रयणक्रिया। तयोः द्रव्यं तु पुस्तकमिति एकमेव द्रव्यं वर्तते। तस्य द्रव्यस्य पृथक् शक्तिः नाम क्रियानिरूपित पृथक् शक्तिः, पठनक्रियानिरूपिता शक्तिः क्रयणक्रियानिरूपिता शक्तिः भिन्ना वर्तते। तत्र तादृशे प्रसङ्गे प्रधानम् अनुरुध्यते। गुणाश्रया प्रधानम् अनुरुध्यते। गुणाश्रया नाम अप्रधान गुण नाम अप्रधानाश्रया प्रधानम् अनुरुध्यते। अप्रधानक्रिया या वर्तते सा क्रिया प्रधानम् अनुरुध्यते। अर्थात् प्रधानक्रिया या वर्तते तन्निरूपित कर्मत्वमस्ति चेत् तदनुरुध्यते नाम तम् अनुसृत्य गच्छति इत्यर्थः। गुणाश्रया सा शक्तिः प्रधानम् अनुरुध्यते। कः अर्थः? क्रयणक्रिया पठनक्रिया अस्ति। पठनक्रियायाः प्रधानत्वं, क्रयणक्रियायाः अप्रधानत्वं। गुणाश्रया शक्तिः नाम क्रयणक्रियानिरूपितकर्मत्वशक्तिः पुस्तके अस्ति। तस्य वाचकः गुणाविभक्तिप्रत्ययः। सः कथं भवति इति वदति। प्रधानम् अनुरुध्यते अर्थात् प्रधानक्रिया पठ्यते इति तिङन्तं तत्र पठनक्रिया अन्निरूपिताया शक्तिः कर्मत्वशक्तिः तदपि गुणाश्रया या वर्तते गुणाश्रयकर्मत्वम् अप्रधानभूतक्रियाश्रयकर्मत्वं यदस्ति तद् प्रधानभूतकर्मम् अनुसृत्य गच्छति इत्यर्थः भवति। इह अर्थानाम् एकवाक्योपात्तानां समन्वयो भवति। तत्र द्वयोः प्रधानयोः समत्वान्निठः अङ्गाङ्गिभावः नोपपद्यते नापि द्वयोर्गुणयोः। अत्र विषयः भवतु। एतत् सर्वं किं वदति? स्वादिनि नमुल् इति एकं सूत्रं वर्तते अष्टाध्याय्यां। नमुल् प्रत्ययविधायकं सूत्रमिदं। तत्र भाष्ये कश्चन सिद्धान्तः उक्तः। सः सिद्धान्तः अनया कारिकया अस्याः अनन्तरं विद्यमानया कारिकया च बोध्यते भर्तृहरिणा। भर्तृहरिः महाभाष्यस्यापि टीकाकर्ता वर्तते। महाभाष्यमिति अष्टाध्याय्याः भाष्यं टीका। तस्य पुनः व्याख्यानानि सन्ति। कैयटेन लिखित प्रदीप, नागेशभट्टेन उद्योत, वैद्यनाथपाणिगुण्डे छाया, एवं भर्तृहरिणा दीपिका व्याख्या। तथा अतः तत्र विद्यमानाः अंशाः अत्र वाक्यपदीये दृश्यन्ते एव। कः सिद्धान्तः अत्र अधुना उच्यते भर्तृहरिणा। कः सिद्धान्तः इति चेत् प्रधानक्रियामनुसृत्य कर्मत्वम् उक्तं तर्हि तदाधारेणैव तत्र विभक्तिः भवति। यद्यपि अप्रधानक्रियानिरूपितकर्मत्वं तत्र स्यात्।
इति अस्यां कारिकायाम् उक्तम्। तदनन्तरं या कारिका अस्ति तत्रापि स एव विषयः। प्रधानविषया शक्तिः प्रत्ययेनाभिधीयते यदा गुणे तदा तद्वद् अनुक्तापि प्रकाशते। प्रधानविषया शक्तिः यदा यदा नाम यस्मिन् प्रयोगे तत्र यत्र इति उक्तं पूर्वस्यां कारिकायाम् अत्र यदा इति वदति। यदा प्रधानविषया शक्तिः प्रत्ययेन अभिधीयते प्रधानविषया शक्तिः प्रत्ययेन यदा अभिधीयते तदा गुणे गुणे शक्तिः अनुक्तापि तद्वत् प्रतीयते। गुणे शक्तिः अनुक्तापि तद्वत् प्रकाशते। प्रधानविषया शक्तिः प्रत्ययेन अभिधीयते। पठ्यते इति प्रधानक्रिया तत्र कः अभिधीयते कर्म किमभिधीयते कर्म कर्मत्वशक्तिः अभिधीयते केन तिङ् प्रत्ययेन अभिधीयते। तदा तस्मिन् सन्दर्भे गुणे अप्रधानक्रिया या वर्तते क्रयणक्रिया तत्र अनुक्तापि शक्तिः नाम कर्मत्वशक्तिः क्रीत्वा इत्यत्र त्वा प्रत्ययेन अनुक्तापि तद्वत् प्रकाशते। तद्वत् नाम उक्तवत् अभिहितवदेव प्रकाशते इति अर्थः। प्रधानविषया शक्तिः प्रत्ययेनाभिधीयते यदा गुणे तदा तद्वत् अनुक्तापि प्रकाशते। यदा यस्मिन् प्रयोगे प्रधानविषया शक्तिः प्रत्ययेनाभिधीयते प्रधानविषया शक्तिः नाम पठ्यते इत्यत्र तिङन्तेन प्रधानक्रियया पुस्तकम् इति तत्र विद्यमाना कर्मत्वशक्तिः पठ्यते इत्यत्र तिङा अभिधीयते तद्वत् गुणेऽपि गुणे नाम क्रयणक्रिया अप्रधानभूता क्रिया गुणक्रिया तस्मिन्नपि अनुक्तापि क्रीत्वा इत्यत्र त्वाप्रत्ययेन कर्म अनुक्तं चेदपि तद्वत् प्रकाशते उक्तवत् प्रकाशते इति अर्थः। प्रधानक्रियावाचिनः धातोः उत्पन्नेन प्रत्ययेन लादिना यदा प्रधानक्रियाविषया कर्मशक्तिः प्रत्याय्यते तदा गुणक्रियाविषयापि साक्षादनुक्तापि तद्वत् प्रकाशते इति इयम् अनुवृत्तिर्व्याख्याता। पूर्वं यदुक्तं तस्यैव अनुवर्तनमत्र अस्यां कारिकायां कृतम् इति वदति। प्रधानक्रियावाचिनः धातोः उत्पन्नेन प्रत्ययेन लादिना प्रधानक्रिया इदं तु उक्तमेव प्रधानक्रियावाचिनः पठनक्रियावाचिनः धातोः पठ इति धातोः प्रत्ययेन तिङ् प्रत्ययेन लादिना प्रत्ययेन लादिना नाम अत्र लट् इति कर्मणि कृतः तेन लादिना ला इत्यादिना यदा प्रधानक्रियाविषया कर्मशक्तिः पठनक्रियानिरूपितकर्मशक्तिः प्रत्याय्यते बोध्यते तदा गुणक्रियाविषयापि क्रयणक्रियाविषयापि साक्षात् अनुक्तापि साक्षात् प्रत्ययेन अनभिहितापि तद्वत् प्रकाशते उक्तवत् प्रकाशते इति इयम् अनुवृत्तिः व्याख्याता इति वदति। अत्र उदाहरणमाह पचावनुक्तं यत्कर्म त्वान्ते भावाभिधायिनी बुधौ शक्त्यन्तरेऽप्युक्ते तद्वद्धर्मः प्रकाशते। वाक्यं किं वदति पक्त्वा ओदनो भुज्यते इति वाक्यम्। किमुदाहरणम् पक्त्वा ओदनः भुज्यते तदुदाहरणम् अधुना अत्र कारिका द्वारा वदति। उदाहरणवाक्यं यद्यपि अत्र साक्षात् नास्ति पश्यन्तु पचावनुक्तं यत् कर्म इति वदति। पच धातूनां कर्म यद्यपि अनुक्तं त्वान्ते त्वान्ते नाम अधुना पच इति त्वान्तः वर्तते तत्र त्वा प्रत्ययेन कर्म अनुक्तम् अर्थात् अत्र पच इति कीदृशः प्रयोगः स्यात् त्वान्तः प्रयोगः स्यात्। पच धातोः त्वान्तप्रयोगः नाम पक्त्वा तत्र यत्कर्म यत्किञ्चित् कर्म ओदनम् इति अत्र न ओदनम् इति कर्म किमिति न दत्तं वयं स्वीकुर्मः ओदनः इति
पक्त्वा इति अनया पंक्त्या सिद्धम् पचौ अनुक्तं यत् कर्म त्वान्ते अर्थात् पच धातुः त्वान्तः तस्मिन् प्रयुक्ते सति कर्म अनुक्तम् ओदनरूपकर्म अनुक्तम् ओदनरूपकर्म अनुक्तं नाम ओदन इति ओदनः इति अथवा ओदनम् इति कर्म वर्तते तत्र विद्यमान कर्मत्वशक्तिः पक्त्वा इत्यत्र त्वा प्रत्ययेन नोक्तम् इति भावाभिधायिनी त्वा प्रत्ययः कमर्थं बोधयति भावार्थं बोधयति भाव अभिधायिनी भावार्थबोधिनी भुजौ अन्या क्रिया का वर्तते भुजक्रिया प्रत्यन्तरेप्युक्ते अर्थात् भुज धातोः लट् प्रत्ययः कीदृशः लट् वा लिट् वा यः कोऽपि वा भवतु सामान्यतया लटः उदाहरणं वदन्ति विशेषाभावे भुज धातोः चत्यन्तरेप्युक्ते अर्थात् भुज धातोः कर्मणि प्रत्ययः कर्तव्यः लट् लकारं कुर्मः भुज इत्यस्य लट् तस्मात् धातोः लट् वर्तमाने कर्मणि कृतश्चेत् किं रूपं प्रथमपुरुषैकवचने भुज्यते इति रूपम् भुजौ शक्त्यन्तरेप्युक्ते अर्थात् भुज धातोः लट् लकारः कर्मण्यर्थे कृतः तत्र शक्त्यन्तरेपि उक्ते नाम तत्र प्रत्ययेन यदि कर्मत्वम् अभिहितं तथापि तद्वद्धर्मः प्रकाशते तद्वद्धर्मः प्रकाशते नाम उक्तवदेव धर्मः प्रकाशते अर्थात् पतधातोः कृतेन प्रत्ययेन यद्यपि अर्थः कर्मत्वशक्तिः नाभिहिता तथापि अत्र भुज इति प्रधानक्रिया या वर्तते तस्मात् कृतेन लाभिना सः अर्थः अभिहितः इति कृत्वा तद्वद्धर्मः प्रकाशते इति वदति अत्र त्वा प्रत्ययस्य तुमर्थग्रहणानुवृत्त्या भाष्यकारमतेन भावे विधानम् भाष्यकारमते कस्मिन् अर्थे विधानं वर्तते भावे विधानं वर्तते इति वदति तुमर्थग्रहण अनुवृत्त्या भवतु इति पपाठ भवतु अत्र तु वाक्यकारस्य विषयः पक्त्वोदनं गम्यते ग्रामः इत्यत्र अनेन न्यायेन द्वितीया न स्यात् इति वार्तिकं प्रत्यादिश्यते एष सर्वोऽपि स एव विषयः वाक्यकाराः बुद्धिक्रिया विषयायां कर्मशक्तौ लेन अभिहितायां तथैव तद्धर्मः तस्य प्रधानस्यैव धर्मः प्रत्यायितत्वा लक्षणः यस्य तद्धर्मः प्रकाशते इति द्वितीया न भवति ओदनात् पक्त्वा ओदनं भुज्यते पुनः एकवारम् किं संज्ञा किम् सम्यक्तया न श्रूयते वा ओहो अन्ये सर्वे श्रोतुं शक्नुवन्ति वा सम्यक् श्रूयते महोदय अस्तु तर्हि उदाहरणकारिका उदाहरणकारिका इत्यर्थो वा किमपि नास्ति अस्यां कारिकायाम् उदाहरणम् उक्तं किं पच इति यदि क्त्वान्तः प्रयुक्तः तन्निरूपितकर्मत्वं यदि नाभिहितं भुज इत्यस्मात् कर्मणि कश्चन प्रत्ययः कृतः तन्निरूपितकर्मत्वम् अत्र उक्तं यदि तर्हि भुज धातोः विहितेन प्रत्ययेन कर्मत्वम् अभिहितम् इति कृत्वा तद्वदेव पच धातोः विहितेन त्वा प्रत्ययेन यद्यपि अनभिहितं कर्म परन्तु अभिहितकर्मवदेव अर्थात् कर्मसंज्ञकात् पुनः प्रथमा एव भवति अनुक्तमिति कृत्वा पच धातु निरूपितकर्मत्वम् अनुक्तमिति कृत्वा ओदन इति कर्मसंज्ञकात् द्वितीया विभक्तिः न भवति पक्त्वा ओदनः भुज्यते किं वाक्यं पक्त्वा ओदनः भुज्यते पच धातुः भुज धातुः पच धातु निरूपितकर्मत्वमपि ओदने अस्ति
भुजधातुनिरूपितकर्मत्वमपि ओदने वर्तते उभयोर्मध्ये एकस्मात् धातोः कर्मणि प्रत्ययः कृतः भुज्यते इति अतः बोधन इत्यस्मात् अभिहिते कर्मणि प्रथमा प्राप्ता एवं पक्त्वा इत्यत्र विद्यमानत्वा प्रत्ययेन कर्म अनभिहितम् अतः तत्र ओदन इत्यस्मात् पुनः द्वितीया प्राप्ता किमधुना कर्तव्यमिति चेत् पक्त्वा इति यः त्वान्तः अस्ति अप्रधानक्रिया इयं प्रधानक्रिया वर्तते भोजनक्रिया अतः भोजनक्रिया इत्यस्मात् यः प्रत्ययः उक्तः तेन कर्मत्वम् अभिहितमिति कृत्वा तदनुसृत्य इदं त्वान्तमपि गच्छति अर्थात् तत्र यद्यपि कर्मत्वं नोक्तं पदधातुनिरूपितकर्मत्वं तथापि प्रधानक्रियामनिरुध्य गच्छति इति उक्तत्वात् तत्र यथा अभिहिते प्रथमा तथैव अत्रापि प्रथमा एतां क्रियां निरूप्यापि ओदन इत्यस्मात् प्रथमा एव भवति अतः पक्त्वा ओदनः भुज्यते पूर्वं यदुदाहरणं स्वीकृतं पुस्तकं क्रीत्वा पठति पुस्तकं क्रीत्वा पठ्यते इति पुस्तकम् इति तत्र नपुंसकलिङ्गशब्दः स्वीकृतः इति कारणेन भेदः कदाचित् स्पष्टः न स्यात् अत्र तु भेदः स्पष्टतया भासते स्पष्टम् अधुना एतावत् सर्वैः अवगतम् तत्त्वोत्तरं भुङ्क्ते इत्यत्र पक्त्वोदनं भुङ्क्ते इत्यत्र प्रतिक्रियापेक्षादेव देवदत्तात् कर्तुः तृतीयापि अस्मान् न्यायान् न भवति पश्यन्तु इदं बहु रुचिरं वर्तते मह्यं रोचते सर्वेभ्यः अपि प्रायः एषः विषयः रुचिकरः एव स्यात् किं वदति अत्र पक्त्वा ओदनं भुङ्क्ते कर्मविषयः समाप्तः कारिकायां तु कर्मविषयः केवलं प्रतिपादितः कर्मत्वम् उक्तम् अनुक्तम् इति कृत्वा कर्तृविषयः अधुना देवदत्तः पक्त्वा ओदनं भुङ्क्ते इति अस्ति देवदत्तः पक्त्वा ओदनं भुङ्क्ते देवदत्तः एव पाकक्रियायामपि कर्ता देवदत्तः एव भोजनक्रियायामपि कर्ता देवदत्तः केन प्रत्ययेन अभिधीयते कर्ता केन अभिधीयते अत्र देवदत्तः पक्त्वा ओदनं भुङ्क्ते इति वाक्ये केन प्रत्ययेन कः अभिधीयते केन प्रत्ययेन कः अभिधीयते इति अत्र क्रियाद्वयमस्ति इति स्पष्टं खलु पाकक्रिया भोजनक्रिया पाकक्रियायाः अत्र त्वा प्रत्ययः कृतः भोजनक्रियायाः भोजनधातोः पचधातोः भुजधातोः पचधातोश्च प्रत्ययो कृतौ पचधातोः त्वा प्रत्ययः कृतः भुजधातोः तिङ् प्रत्ययः कृतः त्वा प्रत्ययः कम् अर्थं बोधयति एवं तिङ् प्रत्ययः कमर्थं बोधयति उभयत्रापि कर्ता देवदत्तः एव अत्र तिङ् प्रत्ययेन कः अर्थः उच्यते कर्ता वा कर्म वा भावो वा उभाभ्यामपि कर्तार्थः एव उच्यते महोदय तथा पक्त्वा इत्यपि कर्तृ एव विहितः खलु पक्त्वा इत्यत्र त्वा प्रत्ययः भावे भवति इति पूर्वं पठितं खलु ओहो तर्हि भुङ्क्ते इत्यनेन कर्तार्थः उच्यते एवं भुङ्क्ते इत्यत्र तिङा कर्तर्थः तिङा कः अर्थः उक्तः कर्तर्थः उक्तः पक्त्वा इत्यत्र कृता प्रत्ययेन कर्ता अभिहितो वा विषयः अवगतो वा सर्वैः भुङ्क्ते इत्यत्र अथवा इदं त्यजन्तु भुङ्क्ते इति आत्मनेपदं दृष्ट्वा कदाचित् संशयः स्यात् भुक्त्वा व्रजति देवदत्तः भुक्त्वा व्रजति प्रीत्वा पठति तदेव भवति भुक्त्वा व्रजति इत्यत्र कर्मद्वयं सम्भवति अतः
ओदनं भुक्त्वा ग्रामं व्रजति इति तत्र स्पष्टं स्फुटं भवति। सर्वत्रापि एक एव कर्म सम्भवति सर्वासु क्रियासु इत्यपि नास्ति, तत्रापि सामर्थ्यम् अपेक्षते। अवगतं खलु? अत्र किमर्थं कर्मद्वयमस्ति इति संशयः कदाचित् स्यात्, सामर्थ्यं तथा भवति। भुक्त्वा व्रजति इत्यत्र कर्मद्वयम् अवश्यं सम्भवति, यतोहि ओदने व्रजनक्रिया नाम गमनक्रिया भवितुं नार्हति इति कृत्वा, अर्थात् गमनक्रियानिरूपितकर्मत्वम् ओदने भवितुम् असम्भवम्, अतः तत्र कर्मद्वयं सम्भवत्येव। परन्तु क्रीत्वा पठति, क्रीत्वा लिखति, क्रयणक्रिया लेखनक्रिया, क्रयणक्रिया करणक्रिया, क्रयणक्रिया पठनक्रिया, एताः क्रियाः परस्परम् एकमेव कर्मं स्वीकर्तुं शक्नुवन्ति, समर्थाः सन्ति। एवं पुस्तकं क्रीत्वा पठति इति पश्यन्तु। अत्र पठति इति तिङ्गा कः अभिहितः? छात्रः, कर्ता अभिहितः। क्रीत्वा इत्यत्र त्वा प्रत्ययेन तु कर्ता अनभिहितः, अतः अनभिहिते कर्तरि छात्र इति कर्तृसंज्ञकात् का विभक्तिः भवेत्? का विभक्तिः भवेत्? शृण्वन्ति वा? अवगच्छन्ति न वा? किञ्चित् कन्फ्यूजन् अभवत्। न, किमपि नास्ति। अत्र छात्रः पुस्तकं क्रीत्वा पठति इति वाक्यम्। अत्र क्रियाद्वयं वर्तते, पूर्ववदेव, सर्वं पूर्ववदेव। भेदः कः? पठति इत्यत्र कर्तरि तिङ् प्रत्ययः अस्ति, पठ्यते इत्यत्र कर्मणि तिङ् प्रत्ययः अस्ति, तावानेव भेदः, सर्वमपि समानम्। अन्यत् पठति इत्यत्र तिङ् प्रत्ययेन कः अभिधीयते? कर्ता खलु? तिङ् प्रत्ययः कस्मिन् अर्थे कृतः? कर्तृर्थे कृतः, अतः एतेन तिङ्गा कः अभिधीयते? कर्ता अभिधीयते। स्पष्टम्? छात्रः पठति, छात्रः पुस्तकं पठति, अत्र पठति इति तिङन्तेन छात्रे विद्यमानकर्तृत्वशक्तिः अभिहिता। क्रीत्वा पठति इति उक्तम्। क्रीत्वा इति वदामश्चेत् तत्र क्री धातोः त्वा इति प्रत्ययः कृतः, तेन त्वा प्रत्ययेन कर्ता नाभिधीयते, त्वा प्रत्ययेन भावार्थः अभिधीयते इति कश्चन पक्षः अस्ति। भाष्ये उक्तमिति पूर्वमपि उपरि व्याख्यायां दृष्टम्। भावार्थे त्वा प्रत्ययः कृतः, अतः क्रीत्वा इत्यत्र त्वा प्रत्ययेन कर्तापि नाभिहितः, अतः क्रयणक्रियायां यः कर्ता, कः कर्ता? कः क्रीणाति पुस्तकम्? छात्रः। छात्रः क्रीणाति, अतः क्रयणक्रियायां कर्ता कः? छात्रः एव। छात्रः एव कर्ता खलु? ओ, अद्य ध्वनिः अन्यथा श्रूयते, मया इदं न योजितम्। कर्ता कः वर्तते? छात्रः। क्रयणक्रियायामपि कर्ता छात्रः एव। तत्र क्रीत्वा इति त्वा प्रत्ययेन तु कर्ता अभिहितो वा? अनभिहितः। तर्हि कर्तृसंज्ञकात् छात्र इत्यस्मात् अनुक्ते कर्तरि का विभक्तिः भवेत्? प्रथमा। अनुक्ते कर्तरि का विभक्तिः? कर्तरि का विभक्तिः भवति अनुक्ते? मया पठ्यते, तर्हि पठनक्रियायाम् अहं कर्त्री अस्मि, अतः अनुक्ते कर्तरि का विभक्तिः कृता? तृतीया विभक्ति। तृतीया खलु? अतः चैत्रः अथवा छात्रः पुस्तकं क्रीत्वा इति यदा क्रयणक्रिया त्वान्तत्वेन प्रयुक्ता, तत्र त्वा प्रत्ययेन कर्ता अनभिहितः इति कृत्वा कर्तृसंज्ञकात् छात्र इत्यस्मात् का विभक्तिः कर्तव्या? तृतीया विभक्तिः कर्तव्या।
परन्तु अनन्तरं मुख्या क्रिया वर्तते, प्रधानक्रिया अस्ति पठति इति क्रिया, तत्र तिङ् प्रत्ययेन कर्ता अभिहितः। अतः अधुना एकेन अभिहिता कर्तृत्वशक्तिः, अप्रधानक्रियया अनभिहिता कर्तृत्वशक्तिः। एकां निरूप्य अनुक्ते कर्तरि तृतीया प्राप्नोति, अप्रधानक्रियां निरूप्य अनुक्ते कर्तरि तृतीया प्राप्ता, प्रधानक्रियां निरूप्य उक्ते कर्तरि प्रथमा प्राप्ता। अधुना का विभक्तिः कर्तव्या इति प्रश्नः अवगतो वा सर्वैः? आम् आचार्य। अन्ये सर्वेपि अवगतवन्तः खलु? अधुना तत् पश्यन्तु। अत्र पक्त्वा ओदनं भुङ्क्ते इत्यत्र पचिक्रियापेक्षादेव देवदत्तात् कर्तृतृतीयापि, अर्थात् पचिक्रिया नाम पक्त्वा इति त्वान्तः नाम भावार्धे विहितः त्वा प्रत्ययः। अत्र त्वा प्रत्ययेन कर्ता अनभिहितः। कर्ता कः इति अस्मिन् वाक्ये नोक्तम्। अत्र देवदत्ता इति वदति कश्चन कर्ता, यः कोऽपि कर्ता भवत्येव, कर्तारं विना क्रिया न भवति इति कारणेन देवदत्तः इति कर्ता। सः कर्ता पक्त्वा इत्यत्र विद्यमानेन त्वा प्रत्ययेन नाभिधीयते। अतः पचिक्रियापेक्षादेव पचनक्रियां निरूप्य देवदत्ता इत्यत्र विद्यमाना शक्तिः अनभिहिता इति कृत्वा देवदत्तात् का विभक्तिः प्राप्ता? तृतीया विभक्तिः प्राप्ता। कस्मिन् अर्थे? कर्तरि। देवदत्तात् कर्तृतृतीया प्राप्ता। सापि कथं बाध्यते नाम सापि कथम् अधुना निवार्यते? वस्तुतः तत्र कर्तरि तृतीया नेष्टा, अप्रधानक्रिया निरूपित अनुक्ते कर्तरि या तृतीया प्राप्ता सा कथं वार्यते? यथा अनुक्ते कर्मणि द्वितीया वारिता तथैव। पूर्वं पक्त्वा ओदनः भुज्यते इत्यत्र कारिकायाम् उक्तं खलु, प्रधानक्रियाम् अनुसृत्य अप्रधानक्रिया अपि भवति। प्रधानक्रियया यदि कर्मत्वम् अभिहितं, अप्रधानक्रिया निरूपितकर्मत्वशक्तिः तत्र विभक्त्या नोच्यते। किमर्थम्? अप्रधानक्रिया प्रधानक्रियाम् अनुसृत्य गच्छति। तथा अत्रापि पक्त्वा भुङ्क्ते इत्यत्रापि प्रधानक्रिया भोजनक्रिया, भुङ्क्ते इति तत्र तिङा कर्तुः अभिधानं वर्तते। तेन पक्त्वा इति अप्रधानक्रिया अपि तन्निरूपितकर्तृत्वम् अस्ति चेदपि अनुक्ते कर्तृतृतीया न भवति। कुतः? अप्रधानक्रिया प्रधानक्रियाम् अनुसृत्य गच्छति इति पूर्वम् उक्तत्वात् इति अत्र अभिप्रायः। देवदत्तात् कर्तृतृतीयापि अस्मान् न्यायात् न भवति। पूर्वं यः विषयः उक्तः तेन विषयेन अत्र अनुक्ते कर्तरि देवदत्त इत्यस्मात् तृतीया न भवति। पक्त्वा ओदनं गम्यते ग्रामः इत्यत्र तु गमि प्रत्ययेन ओदनगता कर्मशक्तिर्नाभिहिता इति भवति द्वितीया। एतस्मात् भिन्नम् उदाहरणं दर्शयति। पूर्वम् उक्तं खलु, सर्वत्रापि एकमेव कर्म न सम्भवति, केषुचित् तादृशं सामर्थ्यं भवति। अत्र गमनक्रिया अस्ति, पाकक्रिया अस्ति, उभयोः एकं कर्म भवितुं नार्हति। ग्रामः पक्त्वा गम्यते इति वक्तुं न शक्यते, ओदनः पक्त्वा गम्यते इति वा न शक्यते वक्तुं। कुतः? गमनक्रियायाम् ओदनस्य कर्मत्वं न सम्भवति, एवं पाकक्रियायां ग्रामस्य कर्मत्वं न सम्भवति इति हेतोः। विषयः कः? अत्र क्रियाद्वये निरूपितकर्मद्वयं वर्तते। पाकक्रियानिरूपितकर्मत्वम् ओदने, गमनक्रियानिरूपितकर्मत्वं च ग्रामे। अतः एकस्मात् गम्यते इत्यत्र यदि तिङा कर्म अभिहितं तथापि कर्म अभिहितं चेदपि किं कस्मात् द्वितीया भवति? ओदन इत्यस्मात् द्वितीया भवत्येव। कुतः? ओदन इति कर्म पाकनिरूपितकर्म। अतः अत्र गम्यते इत्यत्र तिङा कर्म अभिहितं चेदपि ओदन इत्यत्र तस्य सम्बन्धः एव। तत्र विद्यमान कर्मत्वशक्तिः, ओदने विद्यमाना कर्मत्वशक्तिः गमधातोः विहित तिङ् प्रत्ययेन नाभिधीयते इति कृत्वा अत्र ओदन इत्यस्मात् अनभिहिते कर्मणि द्वितीया तु भवति। पक्त्वा इत्यत्र त्वा प्रत्ययेन तु कर्म नाभिधीयते इति कृत्वा
तत्र सर्वदा अपि ओदनमिति अनभिहितं कर्म पक्त्वा इति त्वान्त निरूपिते अतः ओदन इत्यस्मात् अनभिहिते कर्मणि द्वितीय एवं ग्राम इत्यत्र कर्मत्वं यद् वर्तते तत्तु गम धातोः विहितेन तिङ् प्रत्ययेन अभिहितम् इति कृत्वा अभिहिते कर्मणि प्रथमा विभक्तिः अतः ग्रामः गम्यते इति तत्र सिद्धम् पक्त्वा ओदनं गम्यते ग्रामः इत्यत्र तु गमि प्रत्ययेन ओदनगता कर्मशक्तिः नाभिहिता गमि प्रत्ययेन नाम गम धातोः विधीयमानेन तिङ् प्रत्ययेन अथवा विहितेन तिङ् प्रत्ययेन कर्मशक्तिः ग्रामे विद्यमाना कर्मशक्तिः उक्ता न तु ओदने कर्मशक्तिः नाभिहिता कुत्र विद्यमाना कर्मशक्तिः ओदनगता कर्मशक्तिः नाभिहिता इति कृत्वा ओदन इत्यस्मात् द्वितीया तु भवत्येव इति एतावता निरूपितं यद्यपि साधन एकाद समवेतायां संख्यायां भुज्यते इति विभक्तिरुत्पद्यते तथापि भवतु एतावता इयं कारिका समाप्ता अनन्तरम् उदाहरणान्तरमाह इति अन्यत् उदाहरणम् अत्र बोधयति अन्यस्यां कारिका इषेश्च गमि संस्पर्शात् ग्रामे योलो विधीयते इति एषः विषयः पुनः श्वः पठ्यते अत्र समापयामि।